तो शुरू करते हैं सर्वप्रथम रुद्र शाप विमोचन विधि। ओम अस्य श्री विष्णुर्दिव्य सहस्रनाम्नां रुद्रशाप विमोचन मंत्रस्य महादेव ऋषिः अनुष्टुप छन्दः श्री रुद्रानुग्रह शक्तिर्देवताः सुरेशः शरणं शर्मेति बीजम् अनन्तो हुत भुक्तेति शक्तिः सुरेश्वरायेति किलकम् रुद्रशाप विमोचने विनियोगः। ओम क्लीं ह्रां अंगुष्ठाभ्यां नमः। ओम ह्रीं तर्जनीभ्यां नमः। ओम ह्रूं मध्यमाभ्यां नमः। ओम ह्रैं अनामिकाभ्यां नमः। ओम ह्रौं कनिष्ठिकाभ्यां नमः। ओम ह्रः करतलकरपृष्ठाभ्यां नमः। ओम क्लीं ह्रां हृदयाय नमः। ओम ह्रीं शिरसे स्वाहा। ओम हुं शिखायै वषट। ओम ह्रैं कवचाय हुं। ओम ह्रौं नेत्रत्रयाय नमः। ओम युः अस्त्राय फट। ओम क्लीं ह्रां ह्रीं रुं रें रों रः स्वाहा। ओम क्लीं ह्रां ह्रीं रुं रें रों रः स्वाहा। ओम क्लीं ह्रां ह्रीं रुं रें रों रः स्वाहा। ओम क्लीं ह्रां ह्रीं रुं रें रों रः स्वाहा। ओम क्लीं ह्रां ह्रीं रुं रें रों रः स्वाहा। ओम क्लीं ह्रां ह्रीं रुं रें रों रः स्वाहा। ओम क्लीं ह्रां ह्रीं रुं रें रों रः स्वाहा। ओम क्लीं ह्रां ह्रीं रुं रें रों रः स्वाहा। ओम क्लीं ह्रां ह्रीं रुं रें रों रः स्वाहा। ओम क्लीं ह्रां ह्रीं रुं रें रों रः स्वाहा। ओम क्लीं ह्रां ह्रीं रुं रें रों रः स्वाहा। ओम विष्णोः सहस्रनाम्नां यो न कृत्वा शापमोचनं पठेच्छुभानि सर्वाणि स्तुस्तस्य निष्फलानि तुम् इति श्री अगस्त्य संहितायां विष्णोः सहस्रनाम्नां रुद्रशाप विमोचन विधिः। ओम अस्य श्री विष्णुर्दिव्य सहस्रनाम स्तोत्र मंत्रस्य भगवान् वेदव्यास ऋषिः श्री विष्णोः परमात्मा देवता अनुष्टुप छन्दाः अमृतांशुद्भवो भानुरिति बीजम् देवकी नन्दनः स्रष्टेति शक्तिः त्रिसामा सामगः सामेति हृदयम् शङ्खवृन्नन्दकी चक्रीति कीलकम् शारङ्गधन्वा गदाधर इत्यस्त्रम् रथाङ्गपाणिरक्षोभ्य इति कवचम् उद्भवः क्षोभणो देव इति परमो मन्त्रः श्रीमहाविष्णुप्रीत्यर्थे जपे विनियोगः। ओम विश्वं विष्णुर्वषट्कार इत्यङ्गुष्ठाभ्यां नमः। अमृतांशुद्भवो भानुरिति तर्जनीभ्यां नमः। ब्रह्मण्य ब्रह्मकृत् ब्रह्मेति मध्यमाभ्यां नमः। सुवर्णमिन्दुरक्षोभ्य इत्य अनामिकाभ्यां नमः। निमिषो अनिमिषः स्रग्विति कनिष्ठिकाभ्यां नमः। रथाङ्गपाणिरक्षोभ्य इति करतलकरपृष्ठाभ्यां नमः। अथ हृदयादिन्यासः सुव्रतः सुमुख सूक्ष्म ज्ञानाय हृदयाय नमः। सहस्रमृदा विश्वात्मा ऐश्वर्याय शिरसे स्वाहा। सहस्रार्चिः सप्त जिह्वा शक्त्यै शिखायै वौषट। त्रिसामा सामगः साम बलाय कवचाय हुं। रथाङ्गपाणिरक्षोभ्यः तेजसे नेत्राभ्यां वौषट। सारङ्गधन्वा गदाधर वीर्याय अस्त्राय फट। ऋतोः सुदर्शनः कालः भूर्भुवः स्वरम् इति दिग्बन्धः। ओम श्री गणेशाय नमः। अथ नारायण ध्यानम्। ओम सशङ्खचक्रं सकिरीटकुण्डलं सपीतवस्त्रं सरसीरुहेक्षणम् समहारवक्षः स्थलकौस्तुभश्रियम् नमामि विष्णुं शिरसा चतुर्भुजम्। ओम विष्णवे नमः। श्री विष्णुर्दिव्य सहस्रनाम स्तोत्रम्। ओम यस्य स्मरणमात्रेण जन्म संसार बन्धनात् विमुच्यते नमस्तस्मै विष्णवे प्रभविष्णवे नमः। समस्त भूतानाम् आदिभूताय बुभृते अनेकरूपरूपाय विष्णवे प्रभविष्णवे। वैशम्पायन उवाच श्रुत्वा धर्मान् शेषेण पावनानि च सर्वशः युधिष्ठिरः शान्तनवम् पुनरेवाभ्यभाषत। युधिष्ठिर उवाच किमेकम् दैवतम् लोके किं वाप्येकम् परायणम् स्तुवन्तः कम् कमर्चन्तः प्राप्नुयुर्मानवः शुभम्
को धर्मः सर्वधर्माणां भवतः परमो मतः किं जपन्मुच्यते जन्तुर्जन्म संसारबन्धनात्। भीष्म उवाच जगत्प्रभुं देवदेवम् अनन्तं पुरुषोत्तमम् स्तुवन्नाम सहस्रेण पुरुषः सततोत्थितः तमेव चार्चयन् नित्यं भक्त्या पुरुषमव्ययम् ध्यायन् स्तुवन्नमस्यांश्च यजमानस्तमेव च। अनादिनिधनं विष्णुं सर्वलोकमहेश्वरं लोकाध्यक्षं स्तुवन् नित्यं सर्वदुःखातिगो भवेत्। ब्रह्मण्यं सर्वधर्मग्नं लोकानां कीर्तिवर्धनं लोकनाथं महद्भूतं सर्वभूतभवोद्भवम्। एष मे सर्वधर्माणां धर्मोऽधिकतमो मतः यद्भक्त्या पुण्डरीकाक्षं स्तवैरर्चन् नरः सदा। परमं यो महत्तेजः परमं यो महत्तपः परमं यो महद्ब्रह्म परमं यः परायणम्। पवित्राणां पवित्रं यो मङ्गलानां च मङ्गलम् दैवतं देवतानां च भूतानां यो व्ययः पिता यतः सर्वाणि भूतानि भवन्त्यादि युगागमे यस्मिंश्च प्रलयं यान्ति पुनरेव युगक्षये तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णुर्नाम सहस्रं मे शृणु पापभयापहम्। यानि नामानि गौणानि विख्यातानि महात्मनः ऋषिभिः परिगीतानि तानि वक्ष्यामि भूतये। ॐ नमो भगवते वासुदेवाय। ॐ विश्वं विष्णुर्वषट्कारो भूतभव्य भवत्प्रभोः भूतकृद्भूतभृद्भावो भूतात्मा भूतभावनः। भूतात्मा परमात्मा च मुक्तानां परमागतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च। योगो योगविदां नेता प्रधान पुरुषेश्वरः नारसिंह वपुः श्रीमान् केशवः पुरुषोत्तमः सर्वः शर्वः शिवः स्थाणुर्भूतादिर्निर्धिरव्ययः सम्भवो भावनो भर्ता प्रभवः प्रभुरीश्वरः। स्वयंभुः शम्भुरादित्यः पुष्कराक्षो महास्वनः अनादिनिधनो दाता विधाता दातुरुत्तमः अप्रमेयो ऋषिकेशः पद्मनाभो मरप्रभोः विश्वकर्मा मनुस्त्वष्टा स्थविष्ठः स्थविरोध्रुवः अग्राह्यः शाश्वतः कृष्णो लोहिताक्षः प्रतर्दनः प्रभूतस्त्रीककुब्धाम पवित्रं मङ्गलं परम् ईशानः प्राणदः प्राणो ज्येष्ठः श्रेष्ठः प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमः क्रमाः अनुत्तमो दुरादर्शः कृतज्ञः कृतिरात्मवान् सुरेशः शरणं शर्म विश्वरेतः प्रजाभवः अहः संवत्सरो व्यालः प्रत्ययः सर्वदर्शनः अजः सर्वेश्वरः सिद्धः सिद्धिः सर्वाविरच्युताः वृषाकपीरमेयात्मा सर्वयोगविनिः श्रुताः वसुमनः सत्यः समात्मा संमितः समाः अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतेः रुद्रो बहुशिरा बभ्रुर्विश्वयोनिः शुचिश्रवाः अमृतः शाश्वतः स्थाणुर्वरारोहो महातपाः सर्वगः सर्वविद्भानुर्विश्वक्सेनो जनार्दनः वेदो वेदविदव्यङ्गो वेदाङ्गो वेदवित्कविः लोकाध्यक्षः सुराध्यक्षो धर्माध्यक्षः कृताकृताः चतुरात्मा चतुर्व्यूह चतुर्दंष्ट्रश्चतुर्भुजाः राजिष्णुर्भोजनं भोक्ता सहिष्णुर्जगदादिजाः अनघो विजयो जेता विश्वयोनिः पुनर्वसुः उपेन्द्रो वामनः प्रांशुरमोघः शुचिरोर्जिताः अतीन्द्रः सङ्ग्रहः सर्गो धृतात्मा नियमो यमः वेद्यो वैद्यः सदा योगी वीरः माधवो मधुः अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः अनिर्देश्य वपुः श्रीमान् अमेयात्मा महादृदृक् महेश्वासो महीभर्ता श्रीनिवासः सतं गतिः अनिरुद्धः सुरानन्दो गोविन्दो गोविदाम्पतिः मरीचिर्द मनोहंसः सुपर्णो भुजगोत्तमः हिरण्यनाभः सुतपाः पद्मनाभः प्रजापतिः
अमृत्युः सर्वद्रक्सिंह सन्दाता सन्धिमान् स्थिरः अजो दुर्मर्षणः शास्ता विश्रुतात्मा सुरारिः गुरुर्गुरुतमो धाम सत्यः सत्यपराक्रमः निमिषो अनिमिषहस्रग्वि वाचस्पतिरुदारधीः अग्रणिर्ग्रामणिः श्रीमान् न्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्षः सहस्रपाद आवर्तनो निवृत्तात्मा संवृतः सम्प्रमर्दनः अहः संवर्तको वह्निर् अनिलो धरणीधरः सुप्रसादः प्रसन्नात्मा विश्वदृग् विश्वभुक् विभुः सत्कर्ता सत्कृतः साधुर्जहनुर्नारायणो नरः असंख्येयो प्रमेयात्मा विशिष्टः शिष्टकृच्छुचिः सिद्धार्थः सिद्धिसङ्कल्पः सिद्धिदः सिद्धिसाधनाः वृषाहि वृषभो विष्णुर् वृषपर्वा वृषोदरः वर्धनो वर्धमानश्च विविक्तः श्रुतिसागरः सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसुः नैकरूपो बृहद्रूपः क्षिपिविष्टः प्रकाशनः ओजस्तेजोद्युतिधरः प्रकाशात्मा प्रतापनः वृद्धः स्पष्टाक्षरो मन्त्रश्चन्द्रांशुर्भास्करद्युतिः अमृताञ्चुद्भवो भानुः शशबिन्दुः सुरेश्वरः औषधम् जगतः सेतुः सत्यधर्म पराक्रमः भूतभव्यभवन्नाथः पवनः पावनो नलाः कामः कामकृत्कान्तः कामः कामप्रदः प्रभुः युगादिकृद्युगावर्तो नैकमायो महाशनः अदृश्यो व्यक्तरूपश्च सहस्रजिदनन्तजित् इष्टो विशिष्टः शिष्टेष्टः शिखण्डी नहुषो वृषाः क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः अच्युतः प्रथितः प्राणः प्राणदो वासवानुजः अपं निधिरधिष्ठानमप्रमत्तः प्रतिष्ठितः स्कन्दः स्कन्दधरो दूर्यो वरदो वायुवाहनः वासुदेवो बृहद्भानुर् आदिदेवः पुरन्दरः अशोकस्तारणस्तारः शूरः शौरिर्जनेश्वरः अनुकूलः शतावर्तः पद्मी पद्म निवेक्षणः पद्मनाभोरविन्दाक्षः पद्मगर्भः शरीरभृत् महर्धिर्रुद्धवृद्धात्मा महाक्षो गरुडध्वजः अतुलः शरभो भीमः समयज्ञो हविर्हरिः सर्वलक्षणलक्षण्यो लक्ष्मीवान् समितिञ्जयः विक्षरो रोहितो मार्गो हेतुर्दामोदरः सहः महीधरो महाभागो वेगवान् मिताशनः उद्भवः क्षोभणो देवः श्रीगर्भः परमेश्वरः करणम् कारणम् कर्ता विकर्ता गहनो गुहाः व्यवसायो व्यवस्थानः संस्थानः स्थानदो ध्रुवः परर्धिः परमः स्पष्ट स्तुष्टः पुष्टः शुभेक्षणः रामो विरामो विरजो मार्गो नेयो नयो नयः वीरः शक्तिमतां श्रेष्ठो धर्मो धर्म विदुत्तमः वैकुण्ठः पुरुषः प्राणः प्राणदः प्रणवः पृथुः हिरण्यगर्भः शत्रुघ्नो व्याप्तवायुरधोक्षजः ऋतुः सुदर्शनः कालः परमेष्ठी परिग्रहः उग्रः संवत्सरो दक्षो विश्रामो विश्वदक्षिणाः विस्तारः स्थावरः स्थाणुः प्रमाणम् बीजमव्ययम् अर्थोऽनर्थो महाकोशो महाभोगो महाधनः अनिर्विण्णः स्थविष्टो भुर्धर्मयूपो महामखः नक्षत्रनेमिर्नक्षत्री क्षमः क्षामः समीहनः यज्ञ इज्यो महेज्यश्च क्रतुः सत्रम् सतां गतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमम् सुव्रतः सुमुखः सूक्ष्मः सुघोषः सुखद सुरत मनोहरो जितक्रोधो वीरबाहुर्विदारणः स्वापनः स्ववशो व्यापी नैकात्मा नैककर्मकृत् वत्सरो वत्सलो वत्सी रत्नगर्भो धनेश्वरः धर्म गुप्धर्म कृद्धर्मे सदा सत्क्षरमक्षरम्
अविज्ञाता सहस्रांशुर्विधाता कृतलक्षणाः गभस्तिनेमिः सत्त्वस्थः सिंहभूत महेश्वराः आदिदेवो महादेवो देवेशो देवभृद्गुरुः उत्तरो गोपतिर्गोप्ता ज्ञानगम्यः पुरातनः शरीरभूतभृत्पोक्ता कपीन्द्रो भूरिदक्षिणाः सोमपमृतपः सोमः पुरुजित् पुरुषत्तमः विनयो जयः सत्यसन्धो दाशर्ह सत्त्वताम्पतिः जीवो विनयिता साक्षी मुकुन्दो मितविक्रमः अम्बो निधिरनन्तात्मा महोदधिशयन्तकः अजो महार्हः स्वाभाव्यो जितामित्रः प्रमोदनः आनन्दो नन्दनो नन्दः सत्यधर्मा त्रिविक्रमः महर्षिः कपिलाचार्यः कृतघ्नो मेदिनीपतिः त्रिपदस्त्रीदशाध्यक्षो महाशृङ्गः कृतान्तकृत् महावराहो गोविन्दः सुषेणः कनकाङ्गदे गुह्यो गभीरो गहनो गुप्तश्चक्र गदाधरः वेदः स्वाङ्गोजितः कृष्णो दृढः सङ्कर्षणोच्युतः वरुणो वारुणो वृक्षः पुष्कराक्षो महामनाः भगवान् भगहानन्दी वनमाली हलायुधः आदित्यो ज्योतिरादित्यः सहिष्णुर्गतिसत्तमः सुधन्वाखण्ड परशुर्दारुणोद्रविणप्रदाः दिविस्पृक् सर्वद्रव्यासो वाचस्पतिरयो निजाः त्रिसामा सामगः साम निर्वाणं भेषजम्बिषक् सन्न्यासकृच्छमः शान्तो निष्ठा शान्तिः परायणः शुभङ्गः शान्तिदः स्रष्टा कुमुदः कुवलेशयाः गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियाः अनिवर्ती निवृत्तात्मा संक्षिप्ताक्षेमकृच्छिवाः श्रीवत्सवक्षाः श्रीवासः श्रीपतिः श्रीमताम्बराः श्रीदः श्रीशः श्रीनिवासः श्रीनिधिः श्रीविभावनः श्रीधरः श्रीकरः श्रेयः श्रीमान्लोकत्रयाश्रयः स्वक्षः स्वङ्गः शतानन्दो नन्दिर्ज्योतिर्गणेश्वरः विजितात्मा विधेयात्मा सत्कीर्तिश्छिन्न संशयाः उदीर्णः सर्वतश्चक्षुर अनीशः शाश्वतस्थिराः भूषयो भूषणो भूतिर्विशोकः शोकनाशनाः अर्चिष्मानर्चितः कुम्भो विशुद्धात्मा विशोधनाः अनिरुद्धो प्रतिरथः प्रद्युम्नो मितविक्रमः कालनेमिनिः वीरः शौरिः शूरजनेश्वरः त्रिलोकात्मा त्रिलोकेशः केशवः केशिहा हरिः कामदेवः कामपालः कामीकान्तः कृतागमाः अनिर्देश्य वपुर्विष्णुर्वीरोऽनन्तो धनञ्जयः ब्रह्मण्यो ब्रह्मकृद्ब्रह्मा ब्रह्म ब्रह्म विवर्धनः ब्रह्मविद्ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रियः महाक्रमो महाकर्म महातेजा महोरगः महाक्रतुर्महायज्वा महायज्ञो महाहविः स्तव्यः स्तवप्रियः स्तोत्रम् स्तुतिः स्तोतारणप्रियः पूर्णः पुरैता पुण्यः पुण्यकीर्तिरनामयः मनोजवस्तीर्थकरो वसुरेता वसुप्रदाः वसुप्रदो वासुदेवो वसुमनाहविः सद्गतिः सत्कृतिः सत्ता सद्भूतिः सत्परायणः शूरसेनो यदुश्रेष्ठः सन्निवासः सुयामुनाः भूतावासो वासुदेवः सर्वासु निलयो नलाः दर्पः दर्पदो द्रप्तो दुर्धरोऽथा पराजितः विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिरमूर्तिमन् अनेकमूर्तिरव्यक्तः शतमूर्तिः शताननः एको नैकः सवकः किम् यत्तत्पदमनुत्तमम् लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलाः सुवर्णवर्णो हेमाङ्गो वराङ्गश्चन्दनाङ्गदी
वीरः विषमः शून्यो धृताशीरचलश्चलाः अमानी मानदो मान्यो लोकस्वामी त्रिलोकदृक् सुमेधा मेधजोदन्यः सत्यमेधादरादराः तेजोवृषोद्युतिधरः सर्वशस्त्रभृतम्बराः प्रग्रहो निग्रहो व्यग्रो नैकशृङ्गो गदाग्रजः चतुर्मूर्तिश्चतुर्बाहुश्चतुर्व्यूहश्चतुर्गतिः चतुरात्मा चतुर्भावश्चतुर्वेद विदेकपात् समावर्तो अनिवृत्तात्मा दुर्जयो दुरतिक्रमाः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिः शुभङ्गो लोकसारङ्गः सुतन्तुस्तन्तुवर्धनः इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमाः उद्भवः सुन्दरः सुन्दो रत्ननाभः सुलोचनाः अर्को वाजसनः शृङ्गी जयन्तः सर्वविजयी सुवर्णबिन्दुरक्षोभ्यः सर्वभागीश्वरेश्वराः महारदो महागर्तो महाभूतो महानिधिः कुमुदः कुन्दरः कुन्दः पर्जन्यः पावनो नीलाः अमृतांशोऽमृतवपुः सर्वज्ञः सर्वतोमुखः सुलभः सुव्रतः सिद्धः शत्रुजिच्छत्रुतापनाः न्यग्रोदोदुम्बरश्वत्ताश्चाणुराम्रनिषूदनाः सहस्रार्चिः सप्तजिह्वः सप्तैधः सप्तवाहनाः अमूर्तिरनघोचिन्त्यो भयकृद् भयनाशनाः अणुर्बृहत्कृशः स्थूलो गुणबृन्निर्गुणो महान् अद्रुतः स्वद्रुतः स्वास्यः प्राङ्वंशो वंशवर्धनाः भारभृत्कथितो योगी योगीशः सर्वकामदाः आश्रमः श्रवणः क्षामः सुपर्णो वायुवाहनाः धनुर्धरो धनुर्वेदो दण्डो दमयिता दमाः अपराजितः सर्वसहो नियन्ता नियमो यमाः सत्त्ववान् सात्विकः सत्यः सत्यधर्मपरायणः अभिप्रायः प्रियार्होर्हः प्रियकृत् प्रीतिवर्धनः विहाय सगतिर्ज्योतिः सुरुचिर्हुतभुग्विभुः रविर्विरोचनः सूर्यः सविता रविलोचनाः अनन्तो हुतभुग्भोक्ता सुखदो नैकजोग्रजः अनिर्विण्णः सदामर्षि लोकाधिष्ठानमद्भुताः सनातनतमाः कपिलः कपिरव्ययाः स्वस्तिदः स्वस्तिकृत् स्वस्ति स्वस्ति भुक् स्वस्ति दक्षिणाः अरौद्रः कुण्डली चक्री विक्रम्योर्जितशासनाः शब्दातिगः शब्दसहाः शिशिरः शर्वरीकराः अक्रूरः पेशलो दक्षो दक्षिणः क्षमिणम्बराः विद्वत्तमो वीतभयाः पुण्यश्रवणकीर्तनाः उत्तारणो दुष्कृतिः पुण्यो दुःस्वप्ननाशनाः वीरः रक्षणः सन्तो जीवनः पर्यवस्थिताः अनन्तरूपोऽनन्तश्रीर्जितमन्युर्भयापहाः चतुरस्रो गभीरात्मा विदिशो व्यादिशो दिशाः अनादिर्भुर्भुवो लक्ष्मीः सुवीरो रुचिराङ्गदाः जननो जनजन्मादिर्भीमो भीमपराक्रमाः आधारनिलयो धाता पुष्पहासः प्रजागरः ऊर्ध्वगः सत्पथाचारः प्राणदः प्रणवः पणाः प्रमाणम् प्राणनिलयः प्राणभृत् प्राणजीवनाः तत्त्वम् तत्त्वविदेकात्मा जन्म मृत्यु जरातिगः भूर्भुवः स्वस्तरुस्तारः सविता प्रपितामहः यज्ञो यज्ञपतिर्यज्वा यज्ञाङ्गो यज्ञवाहनाः यज्ञभृद् यज्ञकृद् यज्ञि यज्ञभुग्यप्यसाधनाः यज्ञान्तकृद् यज्ञगुह्य मन्नमन्नाद एव च आत्मयोनिः स्वयं जातो वैखानः सामगायनः देवकी नन्दनः स्रष्टा क्षितीशः पापनाशनः शङ्खबृन्नन्दकी चक्री शारङ्गदन्वा गदाधरः रथाङ्गपाणिरक्षोभ्यः सर्वप्रहरणायुधः
सर्वप्रहरणायुध ॐ नम इतीदं कीर्तनीयस्य केशवस्य महात्मनः नाम्नं सहस्रं दिव्यानाम् अशेषेण प्रकीर्तितम् य इदं शृणुयान्नित्यम् यश्चापि परिकीर्तयेत् नाशुभं प्राप्नुयात् किञ्चित् सोमुत्रेह च मानवाः वेदान्तको ब्राह्मणस्यात् क्षत्रियो विजयी भवेत् वैश्यो धनसमृद्धः स्यात् शूद्रः सुखमवाप्नुयात् धर्मार्थी प्राप्नुयात् धर्मम् अर्थार्थी चार्थमाप्नुयात् कामान् वाप्नुयात् कामी प्रजार्थी प्राप्नुयात् प्रजाम् भक्तिमान्यः सदुत्थाय शुचिस्तद्गतमानसः सहस्रं वासुदेवस्य नाम्नाम् एतत् प्रकीर्तयेत् यशः प्राप्नोति विपुलम् ज्ञाति प्राधान्यमेव च अचलं श्रियमाप्नोति श्रेयः प्राप्नोत्यनुत्तमम् न भयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दति भवत्यरोगोद्युतिमान् बलरूप गुणान्वितः रोगार्तो मुच्यते रोगाद् बद्धो मुच्येत बन्धनाद् भयान्मुच्येत भीतस्तु मुच्येतापन्न आपदः दुर्गण्यतितरत्याशु पुरुषः पुरुषोत्तमम् स्तुवन्नाम सहस्रेण नित्यम् भक्ति समन्वितः वासुदेवाश्रयो मर्त्यो वासुदेव परायणः सर्वपाप विशुद्धात्मा याति ब्रह्म सनातनम् न वासुदेव भक्तानाम् अशुभम् विद्यते क्वचित् जन्म मृत्यु जरा व्याधि भयम् नैवोपजायते इमम् स्तवमदीयानः श्रद्धा भक्ति समन्विताः युज्यतात्म सुख क्षान्ति श्रीधृति स्मृति कीर्तिभिः न क्रोधो न च मात्सर्यम् न लोभो नाशुभामतेः भवन्ति कृतपुण्यानाम् भक्तानाम् पुरुषोत्तमे द्यौः स चन्द्रार्क नक्षत्र खन्दिशो भुर्महोदधीः वासुदेवस्य वीर्येण विद्रुतानि महात्मनः ससूरासुरगन्धर्वम् स यक्षोरगराक्षसम् जगद्वशे वर्ततेदम् कृष्णस्य सचराचरम् इन्द्रियाणि मनोबुद्धिः सत्त्वम् तेजो बलम् धृतेः वासुदेवात्मकान्याहुः क्षेत्रम् क्षेत्रज्ञ एव च सर्वागमनमाचारः प्रथमम् परिकल्पते आचार प्रभवो धर्मो धर्मस्य प्रभुरच्युतः ऋषयः पितरो देवा महाभूतानि धातवः जङ्गमा जङ्गमम् चेदम् जगन्नारायणोद्भवम् योगो ज्ञानम् तथा साङ्ख्यम् विद्यः शिल्पादिकर्म च वेदः शास्त्राणि विज्ञानमेतत् सर्वम् जनार्दनद एको विष्णुर्महद्भूतम् पृथक् भूतान्यनेकशः त्रिन्लोकान् व्याप्य भूतात्मा भुङ्क्ते विश्वमुगव्ययः इमम् स्तवम् भगवतो विष्णुर्व्यासेन कीर्तितम् पठिद्य इच्छेत् पुरुषः श्रेयः प्राप्तुम् सुखानि च विश्वेश्वरमजम् देवम् जगतः प्रभवाप्ययम् भजन्ति ये पुष्कराक्षम् न ते यान्ति पराभवम् अर्जुन उवाच पद्मपत्र विशालाक्ष पद्मनाभ सुरोत्तम भक्तानामनुरक्तानाम् त्राता भव जनार्दन श्रीभगवानुवाच यो मम् नाम सहस्रेण स्तोतुमिच्छति पाण्डव सोऽहम् एकेन श्लोकेन स्तुत एव न संशयः नमोऽस्त्वनन्ताय सहस्रमूर्तये सहस्रपादाक्षिशिरोरुबहवे सहस्रनाम्ने पुरुषाय शाश्वते सहस्रकोटियुगधारिणे नमः नमः कमलनाभाय नमस्ते जलशायिने नमस्ते केशवानन्त वासुदेव नमोऽस्तुते वासनाद्वासुदेवस्य वासितं भुवनत्रयम् सर्वभूतनिवासोऽसि वासुदेव नमोऽस्तुते नमो ब्रह्मण्यदेवाय गोब्राह्मणहिताय च
जगद्विताय कृष्णाय गोविन्दाय नमो नमः। आकाशात् पतितं तोयं यथा गच्छति सागरं सर्वदेव नमस्कारः केशवं प्रति गच्छति। एष निष्कण्टकः पन्था यत्र सम्पूज्यते हरेः कुपथं तं विजानीयाद् गोविन्दरहितागमम्। सर्ववेदेषु यत्पुण्यं सर्वतीर्थेषु यत्फलं तत्फलं समवाप्नोति स्तुत्वा देवं जनार्दनम्। यो नरः पठते नित्यं त्रिकालं केशवालये द्विकालम् एककालं वा क्रूरं सर्वं व्यपोहति। दह्यन्ते रिपवस्तस्य सौम्यः सर्वे सदाग्रहाः विलीयन्ते च पापानि स्तवे यस्मिन् प्रकीर्तिते। येन ज्ञातः श्रुतो येनायं पठ्यते स्तवाः दत्तानि सर्वदानानि सुरः सर्वे समर्चिताः। इह लोके परे वापि न भयं विद्यते क्वचित् नाम्नं सहस्रं योदीते द्वादश्यां मम सन्निधौ शनैर्दहति पापानि कल्पकोटिशतानि च। अश्वत्थ सन्निधौ पार्थः तुलसी सन्निधौ तथा पठन्नाम सहस्रं तु गवां कोटिफलं लभेद। शिवालये पठन् नित्यं तुलसी वनसंस्थितः नरो मुक्तिमवाप्नोति चक्रपाणिर्वचो यथा। ब्रह्महत्यादिकं घोरं सर्वपापं विनश्यति। वनमाली गदेशार्घी शङ्खी चक्री च नन्दकी श्रीमन्नारायणो विष्णुः वासुदेवो विरक्षतु। वनमाली गदेशार्घी शङ्खी चक्री च नन्दकी श्रीमन्नारायणो विष्णुः वासुदेवो विरक्षतु। वनमाली गदेशार्घी शङ्खी चक्री च नन्दकी श्रीमन्नारायणो विष्णुः वासुदेवो विरक्षतु। इति श्रीमन्महाभारते शतसाहस्रायां संहितायां वैयासिक्याम् अनुशासनिके पर्वाणि दानधर्मे भीष्मयुधिष्ठिरसंवादे श्रीविष्णोर्दिव्यसहस्रनामस्तोत्रम् सम्पूर्णम्। श्री नारायण अर्पणम् अस्तु। श्री हरि अर्पणम् अस्तु।